कीलकस्तोत्रम्। अस्य श्रीकीलकस्तोत्रमहामन्त्रस्य विशुद्धज्ञानऋषिः अनुष्टुप्छन्दः श्रीचण्डिकादेवता। क्लां बीजं क्लीं शक्तिः क्लूं कीलकं श्रीचण्डिकाप्रसादसिद्ध्यर्थे जपे विनियोगः। क्लाम् इत्यादि षडङ्गन्यासः। ध्यानं शोणप्रभं सोमकलावतंसं पाणिस्फुरत्पञ्चशरेषु चापं प्राणप्रियं नौमि पिनाकपाणे कोणत्रयस्थं कुलदैवतं न। ऋषिरुवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्थधारिणे। सर्वमेतद्विजानीयात् मन्त्राणामपि कीलकं सोऽभिक्षेममवाप्नोति सततं जपतत्परा। सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं। समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हर कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं। स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारस समाप्तिर्न च पुण्यस्य तां यदा वन्नियन्त्रणां। सोऽभिक्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां व चतुर्दश्याम् अष्टम्यां वा समाहितां। ददाति प्रतिगृह्णाति नान्यदेशा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं। यो निष्कीलां विदायैनां नित्यं जपति संस्फुटं स सिद्धसगणसोऽपि गन्धर्वो जायते वने। न चैवाप्यडतस्तस्य भयं कोऽपि गजायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीद य कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधैः। सौभाग्यादिजयत् किञ्चित् दृश्यते ललनाजने तत्सर्वं त्वत्प्रसादेन तेन जाप्यमिदं शुभं। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यकै भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्ष स्तूयते सा न किं जनैः इति कीलकस्तोत्रम्।